षडाननं चन्दनलेपिताङ्गं महोरसं दिव्यमयूरवाहनं रुद्रस्य सूनं सुरलोकनाथं ब्रह्मण्यदेवं शरणं प्रपद्ये जाज्वल्यमानं सुरवृन्दवन्द्यं कुमारधारातटमन्दिरस्थं कन्दर्परूपं कमनीयगात्रं ब्रह्मण्यदेवं शरणं प्रपद्ये द्विषड्भुजं द्वादशादिव्यनेत्रं त्रयीतनुं शूलमसि दधानं शेषावतारं कमनीयरूपं ब्रह्मण्यदेवं शरणं प्रपद्ये सुरारि घोराहवशोभमानं सुरोत्तमं शक्तिधरं कुमारं सुधारशक्त्यायुधशोभिहस्तं ब्रह्मण्यदेवं शरणं प्रपद्ये इष्टार्थसिद्धिप्रदमीशपुत्रं मिष्टान्नदं भूसुरकामधेनुं गङ्गोद्भवं सर्वजनानुकूलं ब्रह्मण्यदेवं शरणं प्रपद्ये यश्लोकपञ्चमिदं पठतीह भक्त्या ब्रह्मण्यदेव विनिवेशितमानसः सन्प्राप्नोति भोगमखिलं भुवि यद्यदिष्टं मन्ते स गच्छति मुदा गुहा साम्यमेव इति श्रीसुब्रह्मण्य पञ्चरत्नस्तोत्रं सम्पूर्णं सन्मङ्गलानि भवन्तु।